स्कन्धः अथ द्वात्रिंशोऽध्यायः 32nd chapter from श्लोका 31 इत्येतत् कथितं गुरुभिः ज्ञानं तद्ब्रह्मदर्शनम् येनानुबुध्यते तत्त्वम् प्रकृतेः पुरुषस्य च ज्ञानयोगश्च मन्निष्ठः नैर्गुण्यो भक्तिलक्षणः द्वयोरप्येक एवार्थः भगवच्छब्दलक्षणः जितेन्द्रिये पृथग्द्वारैः अर्थो बहुगुणाश्रयः एको नानेयते तद्वत् भगवान् शास्त्रवर्त्मभिः क्रियया क्रतुपिल्दानैः तपस्वाध्यायवर्षणैः आत्मेन्द्रियजयेनापि संन्यासेन च कर्मणा योगेन विविधाङ्गेन भक्तियोगेन चैव हि धर्मेण उभयचिह्नेन यत्र वृत्तिनिवृत्तिमान् आत्मतत्त्वावबोधेन वैराग्येन दृढेन च ईयते भगवानिभिः सगुणो निर्गुणस्वदृक्
प्रावोचं भक्तियोगस्य स्वरूपं ते चतुर्विधम् कालस्य च व्यक्तगतेः योऽन्तर्धावति जन्तुषु एवस्य संस्कृतिर्बह्वीः अविद्या कर्म निर्मिताः स्वास्वङ्ग प्रविशन्नात्मा न वेद गतिमात्मनः नैतत्खलाय उपदिशेत् न विनीताय कर्हिचित् न स्तब्धाय न भिन्नाय नैव धर्मध्वजाय च न लोलुपाय उपदिशेत् न गृहारूढचेतसे न भक्ताय च मे जातु न मद्भक्तद्विषामपि श्रद्धानाय भक्ताय विनीताय नसूयवे भूतेषु कृतमैत्राय शुश्रूषाभिरताय च बहिर्जातविरागाय शान्तचित्ताय दीयताम् निर्मत्सराय शुचये यस्याहं प्रेयसां प्रियः यस्याहं प्रेयसां प्रियः
नैनं शृणुयादम्ब श्रद्धया पुरुषस्तकृते यो वाभिदत्ते मच्चित्तः सह्येति पदवीं च मे Namo